ഓം നമോ ഭഗവതേ വാസുദേവായ. അത് പഞ്ചമോധ്യായ. ഈ അധ്യായത്തിൽ ഹിരണ്യകശിപു പ്രഹ്ലാദ സംവാദം, പ്രഹ്ലാദവധത്തിന് ഹിരണ്യകശിപുവിൻ്റെ പ്രയത്നം, പ്രഹ്ലാദനെ വീണ്ടും ഗുരുഗൃഹത്തിൽ സ്ഥാപിക്കുന്നത്. നാരദോവാച പൗരോഹിത്യായ ഭഗവാൻ വൃതകാവ്യ കിലാസുരേഹി ഷണ്ഡാമർക്കോ സുതോ തസ്യ ദൈത്യരാജ ഗൃഹാന്തിഹേ തൗ രാജ്ഞാ പ്രാപിതം ബാലം പ്രഹ്ലാദം നയകോവിദം പാഠയാമാസ്തു പാഠ്യാൻ അന്യാൻ ച അസുരബാലകാൻ യത്തത്ര ഗുരുണാ പ്രോക്തം ശുശ്രവേ അനുപപാഠ ച ന സാധു മനസാ മേനേ സോപരസഗ്രഹാശയം ഏകദാ അസുരരാട് പുത്രം അംഗം ആരോപ്യ പാണ്ഡവാ പഭൃശ കദ്യതാം വത്സ മന്യതേ സാധു യദ്ഭവാന്. പ്രഹ്ലാദോവാച തത്സാധു മന്യേ അസുരവര്യദേഹിനാം സദാ സമുദ്വിഗ്നധിയാം അസദ്ഗ്രഹാത് ഹിതാത്മപാദം ഗൃഹം അന്ധകൂപം വനം ഗതോ യർ ഹരിം ആശ്രയേധ. നാരദോവാച സുത്രാ പുത്ര ഗിരോ ദൈത്യ പരപക്ഷ സമാഹിതഃ ജഗാസബുദ്ധിർബാലാനാം വിദ്യതേ പരബുദ്ധിഭിः സമ്യഗ് വിതാര്യതം ബാല ഗുരുഗേഹേ ദ്വിജാദിഭിः വിഷ്ണുപക്ഷേ പ്രതിച്ഛന്നൈः നാഭിന്ദീദാസ്യദീർയതാ ഗൃഹമാനീതം ആഹൂയ പ്രഹ്ലാദം ദൈത്യയാജഹാഹ പ്രശസ്യ ശ്രഷ്ണയാ വാച സമപൃച്ഛന്ത സാമഭിः വത്സാ പ്രഹ്ലാദ ഭദ്രം തേ സത്യം കഥയ മാമൃഷാ ബാലാ നദീ കുതാസ്തുഭ്യം ഏഷ ബുദ്ധി വിപര്യഃ ബുദ്ധിഭേദേ പരകൃത ഉദാഹോ തേ സ്വതാ ഭവത് ഭണ്യതാം ശ്രോതു കാമാനാം ഗുരൂണാം കുലനന്ദന. പ്രഹ്ലാദോവാച സോപരചേത്യ സദ്ഗ്രാഹ പുംസായന്മയാ കൃതാഃ വിമോഹിതാദിയാം ദൃഷ്ട തസ്മൈ ഭഗവതേ നമഃ. സായദാനുവദ പുംസാം പശുബുദ്ധിർവിബന്ധ്യതേ അന്യ ഏഷ തദന്യോഹം ഇതി ഭേദേ ഗരാസതി സായേഷാത്മാ സ്വപര്യത്യ ബുദ്ധിഭിः ദുരത്യയാനുക്രമണോ നിരുപ്യതേ മുഹ്യന്തി യദ്വർമ്മനി വേദവാദിനോ ബ്രഹ്മാദയോ ഹേഷ ഭിനത്തി മേ മതി. യഥാ ബ്രാഹ്മതയോ ബ്രഹ്മൻ സ്വയം ആകർഷ സന്നിധോ തഥാ മേ വിദ്യതേ ചേതഃ ചക്രപ്രാണി യദൃച്ഛയാ. നാരദോവാച ഏതാ ബ്രാഹ്മണയോ യോക്ത്വാ വിരരാമ മഹാമതിഃ തം നിർബത്സ്യതാ കുപിതഃ സാധീനോ രാജസേവകഃ ആനീയതം അരേ വേത്രം അസ്മാകം യശസ്കരഃ കുലാങ്കാരസ്യ ദുർബുദ്ധേ ചർത്തോ സ്യാദിദോ ദമഃ ദൈദേയ ചന്ദനവനേ ജാതോയം കണ്ടഹദ്രുമഃ യന്മൂലാൻ മൂലപരസ വിഷ്ണുനാളായുധോർഭഗഃ ഇരിതം വിവിധോപായേഹി വിഷയം സർജനാദിഭിः പ്രഹ്ലാദം ഗ്രാരയാമാസ തീവ്രഗസ്യോപപാദനം. തദയേനം ഗുരുർജ്ഞാത്വാ ജ്ഞാതജ്ഞേയേ ചതുഷ്ടയം ദൈത്രേന്ദ്രം ദർശയാമാസ മാതൃഭിഷ്ടം അലങ്കൃതം പാദയോ പതിതം ബാലം പരിനന്ദ്യാശിഷാസുരഃ പരിഷജ്യേ ചിരം ദോർഭ്യാം പരമാം ആപനിർവൃതിം ആരോപ്യാംഗം അവഹായ ഭൂധന്യ അശ്രുകലാഭുഭിः ആസിജ്ജൻ വികസദ്വക്ത്രം ഇതമാഹ യുധിഷ്ഠിരാ. ഹിരണ്യകശിപുർവാച പ്രഹ്ലാദ അനുച്യതാം താര സ്വാദിതം കിഞ്ചിത് ഉത്തമം കാലേനൈതാവൃത ആയുഷ്മൻ യഥശിഷ്ടൽ ഗുരോർഭവാൻ. പ്രഹ്ലാദോവാച ശ്രവണം കീർത്തനം വിഷ്ണു സ്മരണം പാദസേവനം അർച്ചനം വന്ദനം ദാസ്യം സഖ്യം ആത്മനിവേദനം. ശ്രവണം കീർത്തനം വിഷ്ണു സ്മരണം പാദസേവനം അർച്ചനം വന്ദനം ദാസ്യം സഖ്യം ആത്മനിവേദനം. ഇതി പുംസാർപ്പിതാ വിഷ്ണു ഭക്തി ചേന്നവലക്ഷണ ക്രിയതേ ഭവത്യന്ത തന്മന്യേതീതം ഉത്തമം. निशम्य तत्सुधा वजः। हिरण्यकशिपुस्तदा गुरुपुत्रम् उवाचेदं रुषा प्रस्फुरितादरः। ब्रह्मबन्धो किमि तत्ते विभक्षं श्रेदा सदा असारं ग्राहितो बाल मामनादृत्य दुर्मदे। सन्धिः आसदवो लोके दुर्मैत्रा छन्दमवेषिणः तेषाम् उद्यदेहं काले रोगपादहिनाम् इव। गुरुपुत्रोवाच न नामत्प्रणीतं नापरप्रणीतं सुतो वदद्देश तवेन्द्र शत्रो नैसर्गीयं मधुरस्य राजन् नेयच्च मन्यीं करदास्म मानग। नारद उवाच गुरुनेवं प्रतिप्रोक्त भूयं माहासुरासुदं नाचे गुरुमहीयं ते कृतो भद्रा सदी मदिः। प्रह्लादोवाच मदिर्न कृष्णे परदस्वदैव मित्रो विपद्यते गृहव्रतानाम् अदान्तगोपीर्विसरान्तमिश्रं पुनः पुनश्चर्वितचर्वणानां न देविदुसोऽर्थगतिं हि विष्णुं दुराशया ये बहिरर्थमानिनः। अन्धायदान्तेरुपनीयमान वाजीशतन्द्यां गुरुदां निबन्धः नैषामरिस्तावार् उरुक्रमाङ्घ्रीं स्पृश्यते अनर्थोपगमो यदर्थः। महीयसां पादरजोऽभिषेकं निष्किञ्चनानां न वृणीत यावद्। इत्युक्तो परदं पुत्रं हिरण्यकशिपूरुषा अन्धीकृतात्मसोत्सङ्गा निरसेद महीतले। आहामर्षरुषाभीष्ट कषायी भूदलोचनः वन्द्यधामाशयं वन्द्ये निसारयते नैहृदाः। अयं मे भातृहासोऽयं हित्वा सन् सुहृदोदमः पितृव्यहन्त्र्या पादो विष्णुदासवत् अर्चति। विष्णुर्वासोरसो किं नु करिष्यति असमञ्जसा सौहृदं दुस्यजं पुत्रो अहाद्ये पञ्चहयानः। परोप्यपत्यं हृदयदौषधं स्वदेहजोऽभियामयवत्सुदोहितः चिन्त्यातदङ्गं यदुदा आत्मनो हितं शेषं सुखं जीवति यद्विवर्जिनाद्। सर्वे रूपैर्हन्तव्यः सम्भोजशयनासनैः सृहल्लिङ्गधरा शस्त्रु मुनोर्दुष्टम् इवेन्द्रियं नर्हिदास्ते समादिष्टा भद्रा वैशूलपाणयः। तिन्यदंष्टकराळस्य ताम्रा अश्मश्रुशिरोरुहाः नरन्दो भैरवन्नदांस् चिन्दी बिन्दिदिवादिनः आसीनं चाहनान् शूले प्रह्लादं सर्वमर्मसु। परे ब्रह्मण्य निर्दस्य भगवत्याखिलात्मनि युक्तान्मन्यबला आसन् अपुण्ये सेव सत्क्रियाः। प्रयासे अपहदे तस्मिन् दैत्रेन्द्रापरिसङ्गितः चहार तद्वदोपायान् निर्बन्धेन युधिष्ठिरे। दिग्गे दन्तसुखे च अभिचारवपादनैः मायाभिसन्निरोधेच्छे गरदानेरभोजनैः हिमवायु अग्निसलिलैः पर्वताक्रमणैरपि नाशसाग यदा हन्तुम् अभावम् असुरसुदम्। चिन्तां दीर्घतमां प्राप्तः तत्कर्तुं नाभ्यपद्यत। एष मे बहु साधुक्तवादोपया च निर्मिताः त्रैस्ते द्रोहैरसद्धर्मे मुक्तासेनैव तेजसा। वर्तमानोऽभिधिरो वै बालोऽपि अजडधीरयं नाविस्मरति मे नार्यं शुनसेभैव प्रभुः। अप्रमेयानुभावोऽयम् औदशिन्भयोमरः नूनमेतद्विरोधेन मृत्युर्मे भविता न वा। इरिदं चिन्तया किञ्चित् म्लानश्रियम् अधोमुखं षण्डामर्को औशनसो विविक्ता इति होचतुः। जिदं त्वयेन जगत्रयं भ्रुवोः विजृम्भेण त्रस्त समस्तधिष्ण्यवं नार्थस्य चिन्तं दमनादचष्महि न वै शिशूनां गुणदोषयोपदम्। इमं तु पाशाभरणस्य बन्ध्वा निदेहि बीधो न बलायते यदा। बुद्धिच्च पुंसो वयसार्य सेवया यावद्गुरुर्भार्गव आगमिष्यति। तदेद् गुरुपुत्रोक्तम् अनुज्ञेदम् अब्रवीद् धर्मा हि असेव्योद्देष्टव्या राज्यं ये गृहमेधिनां धर्मम् अर्थ च कामं च नितरां जानुपूर्वशः प्रह्लादयावोचतु राजन् प्रसिदावनताय च। यदा त्रिवर्गगुरुभिः आत्मने उपशिक्षितं न साधु मेने तच्चिष्यां द्वन्द्वरामुपवर्णिताम्। यदाचार्य वृत्त गृहमेधिय कर्मसु वयसेर्बालकैः सहस्र सोबहूद कृदर्शनैः अनदान् सहस्रणयावाच प्रत्याहुवाय महाबुधः उवाच विद्वस्तन्निष्ठां कृपया प्रहसन्निव। ते तु तद्गौरवात् सर्वे त्यक्तक्रीडा परिच्छदः बाला न दूषिता धियाः द्वन्द्वराम ईरिते हितैः। पर्युपासत राजेन्द्र तन्यास्तकृते क्षणः तानः करुणामैत्र महाभागवतोऽसुरः। श्रीहरे नमः। इति श्रीमद्भागवते महापुराणे सप्तमस्कन्धे प्रह्लादानुचरिते पञ्चमोऽध्यायः। हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। जय सद्गुरुनाथ महाराज की जय।